ओम श्री गुरुभ्यो नमः। हरिः ओम। ओम प्रतेरथं मिथो कृतमिन्द्रो ओवतु धृष्णुया अस्मिन्नाजौ पुरुहूतश्रवाये एधनभक्षेषु नो वा उत्स्मवातो ओवहति वासो ओ अस्या अधिरतं यदजयत्सहस्रम् रथिरभून्मुद्गलानि गविष्टौ भरे कृतं व्यचेदिन्द्रसेना अन्तर्यच्छ जिघांसतो वज्रमिन्द्राभिदासतः दासस्य वामघवन्नार्यस्य वासनुतर्यवया वधम् उद्नो ह्रदमपि वज्रहृषाणः कूटं स्म तृंहदभिमातिमेते प्रमुष्कभा आरश्रव इच्छमा आनो जिरं बाहु अभरत्स्यशा आसन्न न्याक्रन्दयन्नुपयन्त एनममे हयन् वृषभं मध्य आजेः तेन सुभर्वं शतवत्सहस्रङ्गवामुद्गलः प्रधने जिगाय ककर्दवे वृषभो युक्त आसीदवा आवचेत्सारथिरस्य केशे दुधेर्युक्तस्य द्रवतः सहानस रुच्छन्ति स्म निष्पदो मुद्गलानि उत प्रधिमुदहन्नस्य विद्वानुपायुनग्वं सगमत्र शिक्षन् इन्द्र उदा आवत्पतिमग्न्या आनामरं हतपद्याभिक्खकुद्मान् शुनमष्ट्राव्यचरत्कपर्देवरत्रायान्दार्वानह्यमानः नृम्णानि कृण्वन् बहवे जना आयगाः पस्पशानस्तविषेरधत्ता इमन्तं पश्य वृषभस्य युञ्जङ्काष्ठा आया मध्ये दृगणं शयानम् येन जिगाय शतवत्सहस्रङ्गवामुद्गलः पृतनाज्ये एषो आरे अघाकोन्वी इत्था ददश्चयन् युञ्जन्ति तं वास्था आपयन्ते नास्मै तृणन्नोदकमाभरन्त्युत्तरो धुरो वहति प्रदेदिशत परिवृक्तेव पतिविद्यमानट्पीप्या आनाकोचक्रेणेव सिञ्चन् एषैष्या आचिद्रथ्या आजयेम सुमङ्गलं सिनवदस्तु सातं त्वं विश्वस्य जगतश्चक्षुरिन्द्रासि चक्षुषः वृषाय दाजुं वृषणासिषा आससि चोदयन् वद्भिणा युजा ॐ शान्तिः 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 हरिः ॐ।